नमो भगवते वासुदेवाय। श्रीशुक उवाच अथ विज्ञाय भगवान् सर्वात्मा सर्वदर्शनः सैरन्ध्र्याः कामतप्तायाः प्रियमिच्छन् गृहं ययौ महार्होपस्करैराढ्यं कामोपायोपबृंहितम् मुक्तादामपताकाभिर्भितानशयनासनैः धूपैः सुरभिभिर्दीपैः स्रग्गन्धैरपि मण्डितम् गृहन्तमायान्तमवेक्ष्य शासनात् सद्यः समुत्थाय हि जातसम्भ्रमा यथोपसङ्गम्य सखीभिरच्युतं सभाजयामास सदासनादिभिः तथोद्धवः साधुतयाभिपूजितोऽन्यशीददुर्व्यामभिमृश्य चासनम् कृष्णोऽपि तूर्णं शयनं महाधनं विवेश लोकाचरितान्यनुव्रतः सा मज्जनालेपदुकूलभूषणस्रग्गन्धताम्बूलसुधासवादिभिः प्रसाधितात्मोपससारमाधवं सव्रेडलीलोस्मितविभ्रमेक्षितैः आहूय कान्तान्नवसङ्गमह्रिया विशङ्किताङ्कङ्कणभूषिते करे प्रगृह्य शय्यामधिवेश्य रामया रेमेनुलेपार्पणपुण्यलेशया सानङ्गतप्तकुचयोरुरसस्तथाक्ष्णोर्जिघ्रन्त्यनन्तचरणेन रुजो मृजन्ती दोर्भ्यां स्तनान्तरगतं परिरभ्य कान्तमानन्दमूर्तिमुजहादति दीर्घतापम् सैवं कैवल्यनाथं तं प्राप्य दुष्प्रापमीश्वरम् अङ्गरागार्पणेनाहो दुर्भगेदमयाचत आहोष्यतामिह प्रेष्ठदिनानि कतिचिन्मया रमस्वनोत्सहे त्यक्तुं सङ्गन्तेऽम्बुरुहे क्षणा तस्यै कामवरं दत्त्वा मानयित्वा च मानदः सहोद्धवेन सर्वेश स्वधामागमदर्चितम् दुराराध्यं समाराध्य विष्णुं सर्वेश्वरेश्वरम् यो वृणीते मनोग्राह्यमसत्त्वात् कुमनीष्यसौ अक्रूरभवनं कृष्णः सह रामोद्धवप्रभुः किञ्चिच्चिकीर्षयन् प्रागादक्रूरप्रियकाम्यया सतान्नरवरश्रेष्ठानाराद्वीक्ष्य स्वबान्धवान् प्रत्युत्थाय प्रमुदितः परिष्वज्याभ्यनन्दत न नाम कृष्णं रामं च सतैरप्यभिवादितः पूजयामास विधिवत्कृतासनपरिग्रहान् पादावने जनेरापोधारयन् शिरसा नृपा अर्हणेनाम्बरैर्दिव्यैर्गन्धस्रग्भूषणोत्तमैः अर्चित्वा शिरसा नम्य पादावङ्कगतौ मृजन् प्रश्रयावनतो क्रूरः कृष्णरामावभाषत दिष्ट्या पापो हतः कंसः सानुगो वामिदङ्कुलम् भवद्भ्यामुद्धृतं कृच्छ्राद्दुरन्ताच्च समेधितं युवां प्रधानपुरुषौ जगद्धेतो जगन्मयौ भवद्भ्यान्न विना किञ्चित् परमस्ति न चापरम् आत्मसृष्टमिदं विश्वमन्वाविश्यस्वशक्तिभिः ईयते बहुधा ब्रह्मन् श्रुतप्रत्यक्षगोचरम् यथा हि भूतेषु चराचरेषु मह्यादयो योनिषु भान्ति नाना एवं भवान् केवल आत्मयोनिष्वात्मात्मतन्त्रो बहुधा विभाति सृजस्यथोलुम्पसि पासि विश्वं रजस्तमः सत्त्वगुणैः स्वशक्तिभिः न बध्यसे तद्गुणकर्मभिर्वा ज्ञानात्मनस्ते क्व च बन्धहेतुः देहाद्युपाधेरनिरूपितत्वाद्भवो न साक्षान्नभिदात्मनः स्यात् अतो न बन्धस्तव नैव मोक्षस्यातान्निकामस्त्वयि नो विवेकः
त्वयोदितोऽयं जगतो हिताय यदा यदा वेदपथः पुराणः बाध्येत पाखण्डपथैरसद्भिस्तदा भवान् सत्त्वगुणं बिभर्ति सत्त्वं प्रबोध्य वसुदेवगृहेऽवतीर्णः स्वांशेन भारमपनेतुमिहासि भूमेः अक्षौहिणी शतवधेन सुरेतरां शराज्ञाममुष्य च कुलस्य यशो वितन्वन् अद्येष नो वसतयः खलु भूरिभागायः सर्वदेव पितृभूतनृदेवमूर्तिः यत्पादशौचसलिलं त्रिजगत्पुनाति सत्त्वं जगद्गुरुरधोक्षजयाः प्रविष्टः कः पण्डितस्त्वदपरं शरणं समीयाद्भक्तप्रियादृतगिरः सुहृदकृतज्ञात् सर्वान् ददाति सुहृदो भजतोऽभिकामानात्मानमप्युपचयापचयौ न यस्य दिष्ट्या जनार्दन भवानिह नः प्रतीतो योगेश्वरैरपि दुरापगतिः सुरेशैः छिन्द्याशु नः सुतकलत्रधनाप्तगेहदेहादिमोहरशनां भवदीयमाया श्रीशुक उवाच इत्यर्चितः संस्तुतश्च भक्तेन भगवान् हरिः अक्रूरं सस्मितं प्राहगीर्भिः सम्मोहयन्निव श्रीभगवानुवाच त्वन्नो गुरुः पितृव्यश्च श्लाघ्यो बन्धुश्च नित्यदा वयन्तु रक्ष्याः पोष्याश्च अनुकम्प्याः प्रजाहिवः भवद्विधा महाभागा निषेव्या अर्हसत्तमाः श्रेयस्कामैर्नृभिर्नित्यं देवाः स्वार्था न साधवः न ह्यं मयानि तीर्थानि न देवामृच्छिलामयाः ते पुनन्त्युरुकालेन दर्शनादेव साधवः स भवान् सुहृदां वै न श्रेयान् श्रेयश्चिकीर्षया जिज्ञासार्थं पाण्डवानां गच्छस्वत्वं गजाह्वयम् पितर्युपरते बालाः सह मात्रासु दुःखिताः आनीताः स्वपुरं राज्ञा वसन्त इति शुश्रुमा तेषु राजाम्बिकापुत्रो भ्रातृपुत्रेषु दीनधीः समो न वर्तते नो नन्दुष्पुत्रवशगोऽन्धदृक् गच्छ जानीहि तद्वृत्तमधुना साध्वसाधु वा विज्ञाय तद्विधास्यामो यथाशं सुहृदां भवेत् इत्यक्रूरं समादिश्य भगवान् हरिरेश्वरः सङ्कर्षणोद्धवाभ्यां वै ततः स्वभवनं ययौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 48 सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।